ಕುಂಬಳಕಾಯಿ ಹೊಡಿತೀನಿ. ಕುಂಬಳಕಾಯಿ ನೀವೇ ಹೊಡಿತೀರಾ? ನೀವೇ ಹೊಡಿ. ಸ್ವಸ್ತಿರಮಾನುಷೇಭ್ಯಃ ಊರ್ಧ್ವಂ ಜಗಾದಿವೇಶಂ ಷಣ್ಣಾಸ್ತುದ್ಧಿಪದೇ ಶಂಜದಶ್ವರೇ ಓಂ ಶಾಂತಿ ಶಾಂತಿ ಶಾಂತಿಃ. सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपादे स भोगं विश्वतोरुत्वाः अत्येतिष्ठद्दशाङ्गुलं पुरुष एवेदिकं सर्वं यद्भूतं यस्तभव्यम् उदामृतत्वस्तेषानः इदं नेनातिरोहते जायत विराजोऽधिपुरुषः स जातोत्तरिस्सतः पश्चाद्भूमेमधोऽप्रः यत्पुरुषेण अविशः देवायज्ञवदन्वत वसन्तो सीदाज्यं ग्रीष्म इद्वशरद्दभिः सप्त्यास्यासन् प्रजयः त्रिसप्तसमिधः कृताः पूर्वोदयस्यद्वैषः पद्यागं शूद्रो अजायत चन्द्रमा मनसो जातः चक्षुः सूर्यो अजायत मुखादिन्द्रश्चाग्निश्च प्राणाद्भाजोरजायत बागले बोलले सध्यासन् देवाः अभ्योऽसम्भूतः पृथ्वीरसः स विश्वाकर्मणः समवर्तधाति तस्यातुष्टाविदध्रुवमेति तत्पुरुषस्य विश्वमाजनमग्रेः वेदाहमेदं पुरुषं महन्तम् आदित्यवृणं तपसस्परस्तात्ममेव विद्यानं प्रत्ययः भवति नान्यपन्था विद्यते अयनाय प्रजापतिस्त्रिगर्भे अन्तः नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। ओं घोरेभ्यो घोरेभ्यो घोरघोरार्धप्रचोदयात्। ओं ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपते ब्रह्मणोऽधिपते ब्रह्मा शिवो मे अस्तु सदाशिवो। लाइट स्वाहिने नमो वै शरणाय गुरुमहे समेकामाय कामेश्वरो वै शरणो दधातु कुबेराज वै शरणाय महाराजाय नमः। शिवो नाम रूपात्मन्यादेश्वरमङ्गलात्मां परं सर्वत् साम्बधे नमः पार्वतीपते हर महादेव। समहोर्तकाले सूर्याधीनां नवानां ग्रहाणां गृहाणाम् अत्यन्तानुकूलफलसिद्ध्यर्थम् पद्मे स्थितां बद्ध्ववरुणां तां ह्योपह्वये श्रियं चन्द्रां प्रभासं यशनाज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां त्रैलोक्यं అది ఏ వాడಲ್ಲ ఫస్ట్ ఆవు పోనీ కాదు పోను ఫస్ట్ ఆవు పోన్లే దూరంగా ఎంత లేట్ కానీ బట్ట తీయాలి కదా తట్టలో గింజలు వేసుకుంటే ఆయన సెంటర్లోకి వస్తుంది గింజలు తట్ట తీసుకో
నువ్వు తీసుకో లేరా ఫస్ట్ ఆవు నువ్వు పంపే పంపిస్తాను పద పిల్లే ಹೋಗಮ್ಮ ಹೋಗಮ್ಮ ಮಲ್ಲೇಶಪ್ಪ కింద పెట్టామే కింద పెట్టా ಬರ್ರಿ ಅಲ್ಲ ಅಲ್ಲ ಅದೇನೋ ಹುಡುಕ್ರಂದೆ ಅಲ್ಲೇ ಇದೆ ಯಾರು ಯಾರು ನೋಡ್ಬಿಟ್ಟು ಅಕ್ಕಿ ಕವರ್ ಕವರ್ ಸ್ವಲ್ಪ ಅಕ್ಕಿ ತಗೋ ಓಂ ನಮಃ ಶಿವಾಯ ಓಂ ನಮಃ ಶಿವಾಯ